पिशाचस्य श्रीभैरव ऋषिः गायत्री छन्दः श्रीमृत्युञ्जय रुद्रो देवता। ॐ बीजम् जूं शक्तिः सः कीलकम् हौं इति तत्त्वम् चतुर्वर्गफलसाधनाय जपे विनियोगः। श्रीभैरव ऋषये नमः। शिरसि गायत्री छन्दसे नमः। मुखे श्रीमृत्युञ्जय रुद्रदेवतायै नमः। हृदये ॐ बीजाय नमः। गुह्ये जूं शक्तये नमः। पादयोः सः कीलकाय नमः। नाभौ ॐ तत्त्वाय नमः। हृदि विनियोगाय नमः। सर्वाङ्गे ॐ हौं जूं सः। चन्द्रमण्डलमध्यस्थे रुद्रमालविचित्रेति तत्रस्थम् चिन्तयेत् साध्यम् मृत्युम् प्राप्तोऽपि जीवति। ॐ जूं सः हौं शिरः पातु देवो मृत्युञ्जयो मम। श्रीशिवो वैललाटम् च ॐ हौं भ्रुवौ सदाशिवः। नीलकण्ठो वतान्नेत्रे कपरदीमेवताञ्छुति। त्रिलोचनो वताद्गण्डौ नासां मे त्रिपुरान्तकः। मुखम् पीयूषघटभृत्पोष्णौ मे कृत्तिकाम्बरः। हनुं मे हाटकेशानो मुखम् बटुकभैरवः। कन्धराङ्कालमथनो कलङ्गणप्रियोऽवतु। स्कन्दौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु। नखान्मे गिरिजानाथः पायादङ्गुलिसंयुतान्। स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम। कुक्षिम् कुबेरवरदः पार्श्वौ मे मालशासनः। शवः पातु तथा नाभिम् शूलीपृष्ठम् ममावतु। शिश्नम् मे शङ्करः पातु गुह्यम् गुह्यकवल्लभः। कटिम् कालान्तकः पायाद्गूरू मेऽन्धकघातकः। जागरूकोऽवताज्जानो मे कालभैरवः। गुल्फौ पायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु। पादादिमूलपर्यन्तम् सद्यो जातो ममावतु। रक्षाहीनम् नामहीनम् वपुः पात्वमृतेश्वरः। पूर्वम् बलविकरणो दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथ उत्तरे माम् मनोन्मनः। ऐशान्यामीश्वरः पायादाग्नेयामग्निलोचनः। नैरृत्याम् शम्भुरव्यान्माम् वायव्याम् वायुवाहनः। ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः। दशदिक्षु सदा पातु महामृत्युञ्जयश्च माम्। रणे राजकुले द्यूते विषमे प्राणसंशये। पायादोऽञ्जोन्महारुद्रो देवदेवो दशाक्षरः। प्रभाते पातु माम् ब्रह्मा मध्याह्ने भैरवोऽवतु। सायं सर्वेश्वरः पातु निशायां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते माम् महोदयः। सर्वदा। त्रिषु लोकेषु दुर्लभम्। सर्वमन्त्रमयम् गुह्यम् सर्वतन्त्रेषु गोपितम्। पुण्यम् पुण्यप्रदम् दिव्यम् देवदेवाधिदैवतम्। य इदम् च पठेन्मन्त्रम् कवचम् वाचयेत्ततः। तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेद्युद्धम् हत्वा शत्रून् जयम् लभेत्। जयम् कृत्वा गृहम् देवी सप्राप्स्यति सुखम् पुनः। महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात्। इति महामृत्युञ्जय कवचम्।